तथा त्वं हीव षट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुशल्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्धर्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पल्यते देवी त्वमत्सन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपं ते जगतस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्यां गुणात्रय विभाविनी कालरात्रिर्महारात्रिर्मोहोरात्रिश्च दारुणां त्वं श्रीस्तमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणां लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिणी बाणभूषणिवरिघायुधां शौम्याशौ मतराशेषं सौम्यभ्यः स्तुति सुन्दरी परापरणं परमां त्वमेव परमेश्वरी यच्च किञ्चित् कचित् वस्तु शशदवाखिलात्मिके।